शुक्लाम् वरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः प्रमोद अमोद सुरानंदो मदोत्कटः हे रम्ब शंभु लंबकर्णो महाबलः नन्दनो लंपटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरशूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादकः रुद्रप्रियो गणाध्यक्ष कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियसिद्धिपति सिद्धिसिद्धिविनायकः अविघ्नस्तुम्बुरः सिंहवाहनो मोहिनीप्रिय कटङ्गको राजपुत्रशाकलसम्मितो मितः कूष्माण्डसामसम्भूति दुर्जयो धूर्जयो जयाः भूपतिर्भुवनानाञ्च भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनाम् वृषभो ब्रह्मण्यो ब्रह्मविप्रियः ज्येष्ठराजो निधिपतिर्निधिप्रिय प्रतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः कराहति ध्वस्तसिन्धुसलिलः कोषदन्तभित् उमाङ्केली कुतुकी मुक्तिदः कुलपावनः किरीटी कुण्डलीहारी वनमा